हरये नमः गुरुवायूरप्प चरणं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा दशकं 85 जरासन्धवधं राजसूयम् तदो मगधभूभृता शिरनिरोधसङ्क्लेशितं शताष्टकयुधायुतत् उदितयमीश भूभृताम् अनाथशरणायते कमपि भूरुषं प्रागिनोति अयाचत समागत क्षपणमेव किं भूयसा इयासुरभिमागतं तदनु नारदोतीरिदात् युधिष्ठिरमगोत्यमाद् उपयकार्यपर्याकुलः विरुद्धजयिनोद्वरात् उभयसिद्धिरिद्युद्धवे शशं सुषिनिजैः समं पुरमियेत युधिष्ठिरी अशेषदयितायुते त्वयि समागदे धर्मजो विजित्य स गजैर्महीं भवदपाङ्गसंवर्तितैः श्रियं निरुपमां वहन् नगभक्तदासायितं भवन्तमहिमागते प्रहितवान् स भीमार्जुनं गिरिव्रजपुरं गतास्ततनुदेव यूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य स गजिष्णुना त्वमपि राजयुद्ध्वा स्थितः अशान्तसमरोद्धतं विडपपाडनासञ्चया निबाध्य सरससुधं भवनजेन निष्पाटितं विमुच्य नृपतिमुधा समनुगृह्य भक्तिं परां दिदेशितगदस्पृहान् अपि च धर्मकुब्ध्यै भुवः प्रचकृषि युधिष्ठिरे ततनुराजसूयात्वरं प्रसन्नभृतगीभवत् सकलराजगौव्याकुलं त्वमव्ययि जगत्पते द्विजपदावनेजाधिकं सहर्त किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमर्घ्यभूजाविधिं विचार्य सगदेव वाग् अनुगतः स धर्मात्मजः यदत्त भवदे मुधा सदसि विश्वभूतात्मने तथा ससुरमानुषं भुवनमेव तृप्तिं ददौ ततः सपदि चेदिभो मुनिनृपेषु दिष्टस्वहो सभाजयति को जडः पशुबदुर्दुरूढं बडुम् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् उदापतदुदायुतः समपधन्नमुं पाण्डवाः निवार्य निजपक्षगा नभिमुखस्य विद्वेषिणः त्वमेव जगृषे शिरो धनुजधारिणा स्वारिणा जनुस्त्रिदयलब्धया सततचिन्तया शुद्धधीः त्वया स परमे गदाम् अधृतयोगिनां दुर्लभां ततः सुमगिते द्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् कलसदुसुयोधनो दुदमना सपत्नश्रिया मया पितसभामुखे स्थलजल
प्रमादभ्रमे तदा हसितमुक्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि धावदुजृम्भयन् धराभरनिराकृतौ सभदिनामबीजं वपन् जनार्दनमरुत्पुरी निलय पाहि मामया। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।